ॐ दुर्गाय नमः। ॐ शान्त्रे नमः। ॐ शिवाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ धनाय नमः। ॐ वेदाय नमः। ॐ लोकमात्रे नमः। ॐ हरिप्रियाय नमः। ॐ पार्वत्यै नमः। ॐ परमाय नमः। ॐ देव्यै नमः। ॐ अरूपाय नमः। ॐ अनन्तनाय नमः। ॐ रूपाय नमः। ॐ विश्वरूपिण्ये नमः। ॐ पञ्चभूतात्मिकाय नमः। ॐ पराय नमः। ॐ पञ्चकाय नमः। ॐ वाग्मिन्ये नमः। ॐ नभुषे नमः। ॐ प्रत्यग्देवताय नमः। देवमात्रे नमः। ॐ सुरेशाय नमः। ॐ वेदकर्ताय नमः। ॐ मन्त्रिकाय नमः। ॐ वृद्ध्यै नमः। ॐ सङ्ख्याय नमः। ॐ जातवे नमः। ॐ क्रियाशक्ते नमः। ॐ प्रकृत्यै नमः। ॐ मोहिन्यै नमः। ॐ महेन्द्रे नमः। ॐ महाविद्याय नमः। ॐ ज्योतिषत्वे नमः। ॐ महामात्रे नमः। ॐ देव्यै नमः। ॐ चन्द्रिकायै नमः। ॐ चन्द्ररूपिण्यै नमः। ॐ गायत्र्यै नमः। ॐ सावित्र्यै नमः। ॐ शाङ्कर्यै नमः। ॐ वैष्णव्यै नमः। ॐ सेव्याय नमः। ॐ दुर्गाय नमः। ॐ जयाय नमः। ॐ विजयाय नमः। ॐ जयन्त्यै नमः। ॐ अपराजिताय नमः। ॐ शास्त्रे नमः। ॐ वीणापुस्तकधारिणे नमः। ॐ सर्वशक्ते नमः। ॐ शक्तये नमः। ॐ प्रथमाय नमः। ॐ दीक्षाय नमः। ॐ दक्षिणाय नमः। ॐ सर्वमोहिन्ये नमः। ॐ देव्ये नमः। ॐ बुद्धाय नमः। ॐ वेदशास्त्रप्रमाय नमः। ॐ देवदेव्यै नमः। ॐ शिवाय नमः। ॐ धात्रे नमः। ॐ सुमाय नमः। ॐ सुभप्रदाय नमः। ॐ प्रद्युम्ने नमः। ॐ मेनकाय नमः। ॐ देव्यै नमः। ॐ ब्रह्मचारिणे नमः। ॐ कालाय नमः। ॐ धाराय नमः। ॐ निराधाराय नमः। ॐ लाकाय नमः। ॐ बुद्धे नमः। ॐ पूर्णिमाय नमः। ॐ अनुमत्यै नमः। ॐ हृदये नमः। ॐ शिवाय नमः। ॐ अवस्याय नमः। ॐ वैश्वदेवे नमः। ॐ प्रसङ्ग।